ॐ नमः सहमानाय नमः सहमानाय निव्याधिना निव्याधिना आव्याधिनीनाम् आव्याधिनीनाम् पतये नमो नमः पतये नमो नमः नमः ककुभाय नमः ककुभाय निषङ्गिने निषङ्गिने स्तेनानां स्तेनानां पतये नमो नमो पतये नमो नमो निषङ्गिन इषु धिमते निषङ्गिन इषु धिमते तस्कराणां पतये नमो नमो तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो स्थायूनां पतये नमो नमो निचेरवे निचेरवे परिचरायारण्यानां परिचरायारण्यानां पतये नमो नमः पतये नमो नमः नमसृकाविभ्यो नमसृकाविभ्यो जिघागुंसद्भ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो मुष्णतां पतये नमो नमो नमोऽसि मद्भ्यो नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः नक्तञ्चरद्भ्यः प्रकृन्तानां प्रकृन्तानां पतये नमो नमः पतये नमो नमः उष्णीषिणे उष्णीषिणे गिरिचराय गिरिचराय कुलुञ्चानां कुलुञ्चानां पतये नमो नमः पतये नमो नमः इषुमद्भ्यो इषुमद्भ्यो धन्वाविभ्यश्च वो धन्वाविभ्यश्च वो नमो नमः नमो नमः आतन्वानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो प्रतिदधानेभ्यश्च वो नमो नमः नमो नमः आयच्छद्भ्यो आयच्छद्भ्यो विसृजद्भ्यश्च वो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो विद्यद्भ्यश्च वो नमो नमः नमो नमः आसीनेभ्यश्चयानेभ्यश्च वो आसीनेभ्यश्चयानेभ्यश्च वो आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः स्वपद्भ्यो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो धावद्भ्यश्च वो नमो नमः सभाभ्य नमो नमः सभाभ्य सभाभ्यः सभापतिभ्यश्च वो सभाभ्यः सभापतिभ्यश्च वो नमो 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 अश्वेभ्योऽश्व अश्वेभ्योऽश्व पतिभ्यश्च वो नमः पतिभ्यश्च वो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः
ओम शांति शांति शांति। हरिः ओम तत्सत् श्रीकृष्णार्पणमस्तु।